श्रीमन्नारायणीयम् दशकं 75 कंसवधः। प्रातः सन्त्रस्तभुज श्रुतिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्गे राज्ञां च मञ्चान् अभिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौदादिरूढे त्वमपि सह बलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढम् पापिष्टापेहि मार्गात् धृतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रणोदात् अधिकजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोत्तगोपी कुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयतास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस् धावन् गजेन्द्रं क्रीडन्नापात्य भूमौ पुनरभिपततः तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहा मौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविशान्तं त्वां मङ्गल्याङ्गभङ्गी रभसहृतमनो लोचना वीक्ष्य लोकाः हंहो धन्यो हि नन्दो नहि पशुपालाङ्गना नो यशोदा नो धन्ये क्षणा स्म सृजगति वयमेवेति सर्वे शशंसु पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशं गोपेषु त्वं व्यलासीः न खलु बहुजनै तावदा वेदितो भूः दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे झटिति मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणा न्यासतां तत्र चित्रं मृत्यो प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान् हादिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीं चाणूरं तं करोद्ब्राह्मणविगलदसुं पोतयामासितोर्व्यां पिष्टो भून्मुष्टिकोऽपि धृतमतहलिना नष्टशिष्टैर्दधावे कंसः संवार्य तूर्यं कलमतिरविदन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समशिषद् दूरमुत्सारणाय हृष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत्
खड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रही रौग्रसेनिम् सद्यो निष्पिष्टसन्दें भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्येतदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा सभेजे सायुज्यं त्वद्वदोत्था परमपरमियं वासना कालनेमेः तद्भ्रातृन्नष्टपृष्ट्वा धृतमतपितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवममरगुरोः आप्यनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् नारायण अखिलगुरो भगवान् नमस्ते।